योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन श्रीमदादिशङ्कराचार्याणाम् अनुग्रहेण अद्य पुनरेकवारमस्माभिः फाल्गुनमासे कृष्णपक्षे दशम्यां सोमवासरे एतदनुसारं मार्चमासस्य 24 दिनाङ्के 25 वर्षे विद्याव्यासंगं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं विवेकचूडामणिरिति ग्रन्थस्य वयम् आश्रयं कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। अत्र भगवत्पादाः ध्यानसाधनायाः विवरणं कुर्वन्ति। प्रकरणमिदम् अस्माकं लाभाय ज्ञानाय अनुभवाय अनुभूत्यै च वर्तते। अतः समाजे संसारे प्रायः अत्र एकस्मिन् शब्दे द्वयोः प्रश्नयोः समाधानं लभ्यते। एकः प्रश्नः भवति ध्यानमर्थात् किम्, द्वितीयः प्रश्नः भवति साधना अर्थात् किम्। यदि कश्चित् पृच्छति यत् ध्यानमर्थात् किम्, तर्हि वर्तमानकाले अयम् एकः महत्त्वपूर्णः शब्दः अस्ति। किं प्रातःकाले उत्थाय ब्रह्ममुहूर्ते एवमेव सुखासने पद्मासने स्थीयते नेत्रे निमील्ये किमिदं ध्यानं, ध्यानस्य का परिभाषा, ध्यानस्य का व्याख्या। एवं च द्वितीयः प्रश्नः भवति साधना अर्थात् किं, साधना शब्दस्य कः अर्थः भवति। तर्हि एतेषु श्लोकेषु भगवत्पादेन उत्तरं दीयते। तर्हि अत्र अस्माभिः ज्ञातं यत् तत्त्वमसीति महावाक्यस्य यः अनुभवः कर्तव्यः अस्ति तत्र न जाति द्रष्टव्या, न नीति द्रष्टव्या, न कुलं द्रष्टव्यं, न गोत्रं द्रष्टव्यं, न नाम विषये चर्चा चिंता कर्तव्या, न रूप गुणदोष विषयेषु अपि अस्माकं विचारः मास्तु। अर्थात् एतानि सर्वाण्यपि सोपानानि
ध्यानविषये बाधकानि सन्ति इति एतस्य श्लोकस्य एकं तात्पर्यं भवति। देशविषये कालविषये अपि उक्तमस्ति। एका अवस्था आगच्छति, एका भूमि सन्नद्धा सिद्धा भवति चित्तस्य, यस्मिन् समये देशस्यापि आवश्यकता न भवति। अत्र देशशब्दस्य अर्थः कुतः अस्ति? स्थानम्। एवं च कालस्यापि तत्र बाधा न भवति, कालस्यापि दृष्टिः न भवति। एतस्य एकः अर्थः भवति ध्यानविषये कालः अपि न द्रष्टव्यः। प्रारम्भदशायां ब्रह्ममुहूर्तम् इति श्रेष्ठः कालः, किन्तु एका अवस्था आगच्छति, एका भूमिका भवति चित्तस्य। तदनन्तरं यस्मिन् कस्मिन् समये अपि यः कोऽपि मनुष्यः यत्र कुत्रापि येन केन प्रकारेण सः उपविशति चेत् ध्यानावस्थायाः अनुभूतिं कर्तुं सः शक्नोति, किन्तु अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। कदाचित् समूहः बहु उपविष्टः वर्तते, कोलाहलो भवति, तथापि यदि मनुष्यः स्वयम् इच्छति यदत्र मया ध्यानेन उपवेष्टव्यं चेत् सः ध्यानं कर्तुं शक्नोति। यदा कदापि यत्र कुत्रापि सः साधनां कर्तुं शक्नोति इति कृत्वा प्रथमे श्लोके नाम ध्यानसाधना प्रकरणस्य प्रथमे श्लोके भगवत्पादैः यत् इदं स्पष्टं कृतं यत् एतेषां कदापि विचारः न कर्तव्यः। जाति नीति कुल गुण दोष नाम रूप देश काल इत्यादीनि यानि वर्तमान काले चर्च्यमाणानि तत्त्वानि सन्ति। चर्च्यमाणानि तत्त्वानि नाम वर्तमान काले प्रायः एतेषामेव सर्वेषां विषयाणां कुत्रचित् चर्चा भवति। भवतु सर्वेषामपि चर्चा न भवति, किन्तु प्रायः एतेषु कस्यचित् चर्चायामेव अधिकः कालः गच्छति। तत्र प्रथमः एव शब्दः भगवत्पादैः स्थापितः जाति, अत्रैव भवति। जात्यादिर्जातिरेव वा। तर्हि एतेषां विचारः न कर्तव्यः। अस्माभिः लक्ष्यं साधनीयमस्ति ध्यानस्य, अस्माभिः लक्ष्यं साधनीयमस्ति साधनायाः। इदानीं ध्यानसाधनायाः द्वितीये श्लोके भगवत्पादाः किं कथयन्ति तस्यानुसन्धानं कुर्मः। यत्परं सकलवागगोचरं गोचरं विमलबोधचक्षुषः शुद्धचिद्घनमनादिवस्तु यद् ब्रह्मतत्त्वमसि भावयात्मनि। अत्रापि क्रियापदं तु भावय एव अस्ति। आदौ एतस्य श्लोकस्य पदच्छेदः, ततश्च काचित् चर्चा। यत् परं सकलवाक् अगोचरं गोचरं विमलबोधचक्षुषः शुद्धः चिद्घनम् अनादि वस्तु यत् ब्रह्म तत् त्वम् असि भावय आत्मनि इति पदच्छेदः। तर्हि अत्र भगवत्पादाः द्वितीये सोपाने, प्रथमे सोपाने तेषां सर्वेषामपि उल्लेखः कृतः। यत् जाति नीति कुल गुण दोष रूप नाम देश काल आदि सोपानानि दर्शितानि। प्रथमे सोपाने तत्सर्वमागतं, तानि सर्वाण्यपि सोपानानि एकस्मिन् सोपाने स्थापितानि। एवम् उक्तं तेषां विचारः न कर्तव्यः। इदानीं द्वितीये श्लोके भगवत्पादाः कथयन्ति यदि परब्रह्मतत्त्वस्य चिन्तनं कर्तव्यमस्ति ध्यानं कर्तव्यमस्ति साधनायाः दशा प्राप्तव्या अस्ति चेदुक्तं सकलवाक् अगोचरम्, अर्थात् वाक् वाणी। परब्रह्मतत्त्वं वाण्याः अपि विषयः नास्ति। अर्थात्
वाण्या परब्रह्मतत्त्वं प्राप्तुं न शक्यते। तस्य विषये चर्चा भवति, संवादं कर्तुं शक्यते। तस्य यद् वर्णनमस्ति तत् पठित्वा उक्त्वा श्रुत्वा एकं स्वरूपं ज्ञातुं शक्यते, किन्तु सः ईश्वरः वा तद् ब्रह्म वाण्या अपि ग्रहीतुं न शक्यते। कारणं तत्तत्त्वं वाण्याः विषयः नास्ति। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनंदं ब्रह्मणो विद्वान् न बिभेति कदाचन। आनंदं ब्रह्मणो विद्वान् न बिभेति कुतश्चन। एकस्यामेव उपनिषदि अयं मंत्रः वारद्वयम् आगच्छति। तर्हि एतस्य अर्थः भवति अयं मन्त्रः महत्त्वपूर्णः अस्ति, किन्तु एतस्मात् मन्त्रात् अस्माभिः यः भागः स्वीकर्तव्यः अस्ति सः भागः तादृशः वर्तते। यतो वाचो निवर्तन्ते, वाचः निवर्तन्ते अर्थात् पुनरायान्ति, अप्राप्य प्राप्तम् अकृत्वा मनसा सह अर्थात् मनः अपि तत्र योजितम्। अर्थात् ब्रह्मतत्त्वं वाण्याः विषयः नास्ति, तद्वत् ब्रह्मतत्त्वं मनसः अपि विषयः नास्ति। तत्र मनसा अपि किमपि कर्तुं न शक्यते। अर्थात् वाण्या परब्रह्मतत्त्वं ज्ञातुं न शक्यते, तद्वत् मनसा अपि परब्रह्मतत्त्वं प्राप्तुं न शक्यते। गोचरं गोचरं तमगोचरम्। अस्माभिः प्रारम्भदशायामेव यदुच्यते, यत्र स्वयं भगवत्पादाः मङ्गलाचरणरूपेण स्वगुरुं स्मरति, तर्हि तत्र सः बहु प्रेमणा श्रद्धया वदति, सर्ववेदान्तसिद्धान्त गोचरं तम् अगोचरं गोविंदं परमानंदं सद्गुरुं प्रणतोस्म्यहम्। तर्हि अत्रापि गोचरं तम् अगोचरं द्वितीया एकवचनम् अस्ति। प्रणतः अस्मि, अत्रापि अस्मि इति क्रियापदम् अस्ति इति कृत्वा तत्र उक्तं वर्तते यत् भगवत्पादाः अत्र परब्रह्म तत्त्वमपि तादृशं तत्त्वमस्ति यस्य विशेषणाय उक्तं सकलवाक् अगोचरं गोचरं। गोचरम अर्थात अनुभवगम्यम, अगोचरम अर्थात अनुभवरहितम। विमलबोध चक्षुषः बहु महत्वपूर्ण शब्द अयमस्ति। विमलबोध चक्षुषः मम दृष्ट्या अयं शब्दः न विस्मर्तव्यः। विमलबोध इत्यस्य अर्थः भवति निर्मलं ज्ञानम्। चक्षुषः अर्थात नेत्राभ्याम। निर्मल ज्ञान नेत्राभ्याम इदं तत्त्वं निर्मलम् अस्ति, अर्थात ज्ञान चक्षुषा द्रष्टुं शक्यते, अर्थात स्थूल लोचनाभ्याम अपि द्रष्टुं न शक्यते। अर्थात ईश्वरः नेत्रयोः विषयः नास्ति, ब्रह्मतत्त्वं नेत्रयोः विषयः नास्ति, किन्तु ईश्वरः दृष्टेः विषयः अस्ति, दृष्टिकोणस्य विषयः अस्ति। यदि नेत्रयोः विषयः अस्ति इति कश्चित् वदति चेत् ये प्रज्ञाचक्षवः सन्ति ते कदापि परब्रह्म तत्त्वस्य अनुभूतिं कर्तुं न प्रभवन्ति। एवञ्च ईश्वरः जानाति मया केभ्यः नेत्रे प्रदत्ते, एवञ्च केभ्यः मया नेत्रे न प्रदत्ते। अर्थः जन्मना एव ये
प्रज्ञाचक्षवः सन्ति अर्थात द्रष्टुं न प्रभवन्ति तेपि अनुभूतिं कर्तुं प्रभवन्ति। अस्माभिः सूरदासस्य चर्चा क्रियते। सूरदासस्य पदानि सन्ति लक्षाधिक। तेषां सर्वेषामपि पदानाम् आविर्भावः कया रीत्या जातः स्यात्। सः वदति, तस्य कथायां तु अस्माभिः तादृशं श्रुतमस्ति यद् नेत्रे आस्तां, किन्तु यदा ज्ञातं स्थूललोचनाभ्याम् ईश्वरदर्शनं, भगवद्दर्शनं, ब्रह्मतत्त्वस्य दर्शनं न भवति, अपितु अधिकमात्रायां संसारस्य दर्शने एव नेत्रयोः प्रयोगः भवति चेत् का आवश्यकता नेत्रयोः? पश्चात् स्वयमेव नेत्रे निष्कासिते, येन भजने बाधा न भवेत्। नेत्रे भवतः इति कृत्वा इतस्ततः अस्माकं दृष्टिः भवति एवं च संसारस्य दर्शनं भवति। यदि नेत्रे एव न भवतः चेत् भजनमेव भविष्यति। तादृशी कथा वर्तते सूरदासवर्याणां। तर्हि अत्र विमलबोधचक्षुषः चिद्घनं ज्ञानघनम अनादि अर्थात आदिरहितः। यत्र यत्र पुल्लिंग शब्दे प्रयोगः क्रियते तत्र तत्र सर्वाण्यपि विशेषणानि ईश्वरं प्रति गमिष्यन्ति, किन्तु यदि नपुंसकलिंगे प्रयोगः क्रियते चेत् सर्वाण्यपि पदानि ब्रह्म इत्यस्य वा ब्रह्मणः तानि विशेषणानि सन्ति इति अवगन्तव्यम्। शुद्ध चिद घनम अनादि, शुद्ध चिद घनम, सिद्ध घनम चिद घनम इति उच्यते, अर्थात ब्रह्म। चिद घनः इति उच्यते चेदीश्वरः। किन्तु अत्र ब्रह्म तत्त्वस्य चर्चा अस्ति। अनादि शब्दः एकः अस्ति, यस्य शब्दस्य अर्थः भवति यस्य आदिभागः नास्ति, अनादि। एवं च ईश्वराय एकः शब्दः अस्ति आदि, अर्थात सर्वेषामपि प्राणिनां सर्वेषामपि जीवानां यः आदि अस्ति सः आदि, किन्तु यस्य आदि कोऽपि नास्ति सः अनादि। अनादि निधनो विष्णुः, तर्हि तत्र अनादि। तर्हि अनादि एतदपि विशेषणं परमात्मनः ईश्वरस्य ब्रह्मणः वा, आदि एतदपि विशेषणं परमात्मनः ईश्वरस्य ब्रह्मणः वा। तात्पर्यं किं? कः अर्थः? तर्हि यस्य आदि कोऽपि नास्ति सः अनादि, किन्तु यः सर्वेषाम् आदि अस्ति सः आदि, अर्थात ब्रह्मतत्त्वम् अनादितत्त्वम् अस्ति इति अत्र प्रोक्तम्। ब्रह्मतत्त्वम् अनादितत्त्वम् अस्ति, अर्थात तस्य अग्रे कोऽपि नास्ति, सः सर्वेषाम् अग्रे अस्ति, तत् सर्वेषाम् अग्रे अस्ति इति वस्तु। वस्तु शब्दस्य द्वौ अर्थौ भवतः प्रसिद्धरूपेण। कौ द्वौ अर्थौ? तर्हि एकः अर्थः भवति पदार्थः, द्वितीयः अर्थः भवति ब्रह्म। वस्तु शब्दस्य अर्थः भवति ब्रह्म। दार्शनिक परंपरायां वस्तु शब्दस्य अर्थः कृतः अस्ति ब्रह्म। दार्शनिक परंपरायां द्वे उदाहरणे अत्र स्तः। तत्र एकम् उदाहरणं प्रसिद्धं। शास्त्रस्य गुरुवाक्यस्य सत्यबुद्ध्यावधारणं सा श्रद्धा कथिता सद्भिः यया वस्तु उपलभ्यते। यया वस्तु उपलभ्यते, उपलभ्यते नाम प्राप्यते। किं प्राप्यते? ब्रह्मतत्त्वं प्राप्यते। केन प्राप्यते? शास्त्रस्य गुरुवाक्यस्य। यदि अस्माकं श्रद्धा शास्त्रे अस्ति एवं च यदि अस्माकं श्रद्धा गुरुवाक्ये अस्ति चेत्
वस्तुप्राप्तिः भवति। वस्तुप्राप्तिः नाम ब्रह्मप्राप्तिः। एवं च द्वितीयम् उदाहरणं श्रीमद्भागवत महापुराणे प्रथमस्कन्धे प्रथमाध्याये प्रथमः श्लोकः। तत्रैव प्रायः कदाचिदागच्छति। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। द्वितीये धर्मः प्रोषितकैतवोऽत्र परमो निरमत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। अत्र उक्तं वस्तु ब्रह्मतत्त्वं। तर्हि ब्रह्मतत्त्वस्य चर्चा भगवत्पादैः बहुधा कृता वर्तते। यदि भवन्तः चर्पटपञ्जरिका स्तोत्रं पठन्ति चेदपि तत्र ब्रह्मशब्दः आगच्छति। तर्हि एवं प्रकारेण वस्तु यद् ब्रह्मतत्त्वमसि भावय आत्मनि। आत्मनि अर्थात् निजान्तःकरणे आभ्यंतर जगति तव आत्मनि अर्थात त्वयि एव अति एव भावय इति अत्र उक्तं वर्तते। ब्रह्मतत्त्वम् असि तत्तत्त्वं ब्रह्मतत्त्वं। तत्त्वं रहस्यं। तत्त्वशब्दस्य एकः अर्थः भवति रहस्यं। तर्हि यत्किमपि रहस्यमस्ति तद् रहस्यं त्वयि अस्ति अर्थात अन्यत्र नास्ति, बहिः नास्ति, त्वयि अस्ति। तस्य तत्त्वस्य भावय अर्थात तस्य भावना कर्तव्या। यत् तत्त्वं शास्त्रेषु प्रथितं प्रसिद्धं विस्तारितं विस्तृतं परिगणितं चर्चितं निरूपितं समर्पितं प्रोक्तं भाषितं उक्तं निगदितं यत्किमपि उच्यते तत्तत्त्वं त्वयि अस्ति। भवतु शास्त्रेषु विस्तृततया चर्चा कृता अस्ति किन्तु तस्याः चर्चायाः निष्कर्षः त्वयि वर्तते अर्थात् मयि एव अस्ति। मया अन्यत्र परिभ्रमणं कर्तव्यं नास्ति। यत् पिण्डे तद् ब्रह्माण्डे इत्यस्मिन् एकस्मिन् वाक्ये सर्वम् आगच्छति। ब्रह्माण्डे मया यत्किमपि द्रष्टव्यमस्ति, मया यः कोऽपि अनुभवः कर्तव्यः अस्ति चेत् ब्रह्माण्डं प्रति मम दृष्टिः न भविष्यति। एवं च मम दृष्टिः मयि भविष्यति चेदपि अनुभूतिः भविष्यति, अनुभवः भविष्यति। वाण्याः अयं विषयः नास्ति। विमलबोधचक्षुषः निर्मलं ज्ञानम् अस्ति। तर्हि निर्मलं ज्ञानं नाम विवेकचूडामणिरिति ग्रन्थस्य ज्ञानं। निर्मलं ज्ञानं नाम पुराणस्य शास्त्रस्य धर्मस्य वेदस्य सद्ग्रन्थस्य गीतायाः अष्टावक्रगीतायाः इत्येतेषां ग्रन्थानाम् उल्लेखः अस्माभिः कर्तव्यः भवति। यत्र निर्मलं ज्ञानम् अस्ति। निर्मलं ज्ञानं नाम लौकिकं ज्ञानं यत्र नास्ति। ज्ञानस्य लौकिकता यत्र नास्ति। लौकिकं ज्ञानम् अत्र नावश्यकम्, अपि तु पारलौकिकं ज्ञानम् आवश्यकम्, आभ्यन्तरितं ज्ञानम् आवश्यकं, निर्मलं ज्ञानम् आवश्यकं, शुद्धं स्पष्टं च ज्ञानम् आवश्यकं। यस्य ज्ञानस्यैव अस्माभिः सदा सर्वदा चर्चा कर्तव्या भवति तादृशं ज्ञानम् आवश्यकं। नान्यथा कथमुक्तं स्यात् ऋते ज्ञानान्न मुक्तिः। ज्ञानं विना मुक्तिः नास्ति। तर्हि तत्र कीदृशं ज्ञानं? निर्मलं ज्ञानं, विमलं ज्ञानम्। अत्र बोधशब्दः प्रयुक्तः वर्तते ज्ञानाय अर्थात् ज्ञानं। बोधः अर्थात् ज्ञानं। तर्हि अत्र एवं प्रकारेण उक्तं ब्रह्मतत्त्वमसि भावयात्मनि। त्वयि त्वया एतदेव अनुसर्तव्यम्, एतद् ज्ञातव्यम्। सकलवाक् अगोचरम्। अगोचरम् अर्थात् वाण्याः अयं विषयः नास्ति। गो शब्दस्य एकः अर्थः भवति इन्द्रियं वा इन्द्रियाणि। इन्द्रियं तर्हि गोचरम्। इन्द्रियाणि यत्र यत्र चरन्ति तत्र तत्र एतस्य ब्रह्मतत्त्वस्य अनुभवः नास्ति। अर्थात् इन्द्रियेभ्यः ब्रह्मतत्त्वं ज्ञातुं न शक्यते। इन्द्रियैः ब्रह्मतत्त्वं ज्ञातुं न शक्यते।
अर्थात अगोचरम अर्थात इंद्रियैः गोभिः इंद्रियैः ज्ञातुं न शक्यते इति अगोचरम अगोचरम इति उक्तम। गोपीः गोपी शब्दः अस्ति गोप्यः ऊचुः एवं प्रकारेण श्रीमद्भागवत महापुराणे आगच्छन्ति। तर्हि तत्रापि गोपी शब्दस्य अर्थः बहुधा अर्थः भवति। गोपी शब्दस्य अर्थः कीदृशः वर्तते तर्हि तत्र उक्तमस्ति गोपी शब्दस्य कोऽर्थः इति यदि एकः प्रश्नः भवति चेत् गोपी शब्दस्य अर्थः कः तर्हि गोभिः इन्द्रियैः याः पिबन्ति ताः गोप्यः वा इन्द्रियैः या पिबति सा गोपी। अस्माभिः इन्द्रियैः परमात्मनः पानं न क्रियते ताः गोप्यः पिबन्ति। कारणं सर्वाण्यपि इन्द्रियाणि भगवदर्पितानि सन्ति इति कृत्वा गोपी। एवं च गोपी शब्दस्य द्वितीयः महत्वपूर्णः अर्थः कृतः वर्तते याभिः गोपीभिः भगवान् निजान्तःकरणे गोपितः गोपितः नाम रक्षितः ताः गोप्यः सा गोपी वा। गोपयति इति गोपी स्वकीयं श्रीकृष्णं या गोपयति सा गोपी। अर्थात मम कृष्णः अस्ति चेत् मम एव कृष्णः अस्ति। सर्वाः अपि गोप्यः तथा विचारयति। तद्वत् अस्माभिः उच्यते गुर्जर भाषायामपि एकं प्रसिद्धं वाक्यमस्ति यदहं वदामि रोचते तादृशं वाक्यं वर्तते। હું જાણું છું કે ઈશ્વર સૌનો છે પરંતુ હું ભજું છું એવી રીતે જાણે મારો એકલાનો છે। એતસ્ય વાક્યસ્ય यदि પૂર્ણતયા અનુસરણમ કાभिः कृतमस्ति चेत् ताः गोप्यः सन्ति। गोपीभिः एतद्वाक्यं सम्यक् प्रकारेण अनुसरितं वर्तते। वयं जानीमः यद् ईश्वरः सर्वेषाम् अस्ति किन्तु अहं तद्वत् भजामि यथा ईश्वरः ममैव अस्ति। अहं जानामि विभुः सर्वेषाम् अस्ति किन्तु अहं तथा भजामि येन सः ममैव अस्ति। एवं प्रकारेण अनन्यभावेन यदि भजनं क्रियते अनन्यभावेन यदि परमात्मनः अनुसंधानं क्रियते चेत् एतस्य बोधः भवति। तर्हि विमलबोधचक्षुषः नेत्रे भवतु भवतः किन्तु द्रष्टुं शक्तिः अपि अस्ति किन्तु किं द्रष्टव्यमस्ति तद् इदानीम् एकवारम् अस्माभिः ज्ञेयं वर्तते। तद् एकवारं ज्ञातुं शक्यते। मया नेत्राभ्याम् अवलोकनं कर्तव्यमस्ति किन्तु किम् अवलोकनीयं तदर्थं ज्ञानम् आवश्यकम्। धृतराष्ट्रः प्रज्ञाचक्षुः आसीत् किन्तु सः अन्धः किन्तु कुत्र अन्धः पुत्रमोहेन अन्धः। दुर्योधने प्रीतिः अस्ति इति कृत्वा सः मोहान्धः। तादृशाः धृतराष्ट्राः वर्तमानकालेपि सन्ति। भवन्तु नेत्राभ्यां पश्यन्ति किन्तु मोहेन अन्धाः मोहान्धाः इति। तर्हि एवं प्रकारेण अत्र एकं तु तदुक्तं यत् अयम् ईश्वरः वा इदं ब्रह्मतत्त्वं वाण्याः विषयः नास्ति। सर्वासु अपि भाषासु ईश्वर तत्वस्य ब्रह्म तत्वस्य निरूपणं कर्तुं शक्यते किन्तु तस्यां भाषायां तद्वर्णनं श्रुत्वा अनुभूतिः तु स्वेनेव कर्तव्या भविष्यति। तदर्थं कश्चित् अन्यः नागमिष्यति। इदानीं यद् व्याख्यानम् अस्माभिः संस्कृतभाषायां दीयते तदेव व्याख्यानं तमिळ्भाषायां कन्नडभाषायां मलयाळं भाषायां मराठी भाषायां पञ्जाबी भाषायां ग्रीक् भाषायां सर्वासु भाषासु दातुं शक्यते। इदमेव व्याख्यानम् अयमेव विषयः किन्तु तत् श्रुत्वा अनुभूतिस्तु अस्माभिः ध्याने उपविश्य कर्तव्या भविष्यति। तदर्थं शब्दानाम् आवश्यकता नास्ति। शब्दैः श्लोकैः एका भूमिका
स्थिरा भवति, सज्जा भवति, पश्चात् अस्माभिः स्वयमेव तत्र अनुभवः कर्तव्यः वर्तते। किन्तु ईश्वरः यदि वाण्याः विषयः अस्ति चेत् ये बधिराः सन्ति तेषां किम्? यदि ईश्वरः नेत्रयोः विषयः अस्ति ते चेत् ये प्रज्ञाचक्षवः सूरदासाः सन्ति तेषां किं? तेभ्यः किम्? अत उक्तं यद् ईश्वरः वाण्याः अपि विषयः नास्ति, अर्थात् शब्दस्य विषयः नास्ति, अर्थात् बधिराः अपि अनुभवं कर्तुं प्रभवन्ति, ईश्वरः नेत्रयोः अपि विषयः नास्ति, ये प्रज्ञाचक्षवः सन्ति तेपि द्रष्टुं प्रभवन्ति। ईश्वरेण दृष्टिः कुत्रचित् न दत्ता, किन्तु दृष्टिकोणः सर्वत्र प्रदत्तः। दृष्टिकोणदाने ईश्वरेण कदापि पक्षपातः न कृतः। अस्माभिः एतद् अवगन्तव्यं भवति। अनेन स्पष्टता भवति यद् ईश्वरः पक्षपातरहितः समः प्रियः सुहृद्ब्रह्म। श्रीमद्भागवत महापुराणे सप्तमस्कन्धे प्रथमे अध्याये प्रथमः श्लोकः। तर्हि तत्र ईश्वरस्य ब्रह्मतत्त्वस्य सर्वप्रथमं विशेषणं तत् प्रयुक्तं समः, अर्थात् सर्वेभ्यः समानः अस्ति। ईश्वरस्य तादृशः उदात्तः दृष्टिकोणः अस्ति। कुत्रचित् दृष्टिं न ददाति, कुत्रचित् बधिरत्वं ददाति, किन्तु दृष्टिकोणः सर्वत्र वर्तते। एवं च ईश्वरः ब्रह्मतत्त्वं वाण्याः विषयः नास्ति, अर्थात् श्रवणस्य विषयः नास्ति चेद् अहं कर्णाभ्यां शृणोमि वा न शृणोमि कः अर्थः? किमपि न। तर्हि एतादृशं यद् ब्रह्मतत्त्वम् अस्ति तद् ब्रह्मतत्त्वं भाषायाः अपि विषयः नास्ति। ये भाषां न जानन्ति तेपि ब्रह्मतत्त्वं जानन्ति, अर्थात् भाषाज्ञानमपि एतदर्थम् आवश्यकं नास्ति। ब्रह्मतत्त्वं शब्दानां प्राचुर्येण प्रयोगः क्रियते, बहूनां शब्दानां प्रयोगः क्रियते, येन ब्रह्मतत्त्वं सरलतया ज्ञातुं शक्यते, एतदपि नास्ति। शास्त्रं तु तावत् कथयति यः अवगन्तुं शक्नोति तस्मै एकः अपि शब्दः आवश्यकः नास्ति। एवं च यः न अवगन्तुं शक्नोति तस्मै यदि सर्वाण्यपि शास्त्राणि प्रदीयन्ते श्राव्यन्ते चेदपि सः श्रोतुं न शक्नोति, सः ज्ञातुं न शक्नोति। यः अवगमिष्यति अर्थात् ज्ञानं प्राप्स्यति सः शब्दं विना अपि ज्ञानं प्राप्स्यति। एवं च यः न अवगमिष्यति तस्मै यावदुच्यते यावद् कथ्यते तत्सर्वमपि स्वल्पमेव अस्ति, न्यूनमेव अस्ति। अर्थात पुनरेकवारं गुर्जर भाषायां वाक्यमस्ति, जे तमने समजवाना छे ए मौनमांय समजवाना छे અને જે નથી સમજવાના એના માટે તમે ગમે તેટલા શબ્દો બોલશો તો પણ નથી સમજવાના। ब्रह्मतत्त्वमपि तथैव अस्ति। अवगन्तुं शब्दानामपि बाहुल्यं प्राचुर्यम् आवश्यकं नास्ति। शब्दसमूहः अस्ति चेद् ईश्वरस्य वर्णनं कर्तुं शक्यते, एवं च ईश्वरः कीदृशः तद् ज्ञातुं शक्यते, एतादृशं नास्ति। कारणम् अस्माभिः विचारः कर्तव्यः अस्ति यदिदं महत् सत्यं वर्तते। महत् सत्यं कदाचित् कदाचित् केचन वदन्ति महान् सत्यं। महान् सत्यं न, सत्यं शब्द यदि नपुंसकलिंगे प्रयुज्यते चेत् महत्, पुल्लिंगे प्रयुज्यते चेत् महान्, एवं च स्त्रीलिंगे प्रयुज्यते चेत् महती। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं मृतसत्यनेत्र नेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। तर्हि तत्र सत्यशब्दस्य बहुधा प्रयोगः कृतः अस्ति, अर्थात् ईश्वरः सत्यः अस्ति, ब्रह्म सत्यम् अस्ति, वाणी सत्या अस्ति। तर्हि एवं प्रकारेण सत्यः सत्या सत्यं त्रिषु लिंगेषु यः शब्दः त्रिषु लिंगेषु चलति सः शब्दः विशेषणम् अस्ति। एतद् अवगन्तव्यम्। यस्य शब्दस्य रूपाणि त्रिषु लिंगेषु भवन्ति सः शब्दः विशेषणम्, किन्तु यस्य शब्दस्य रूपाणि एकस्मिन्नपि लिंगे न भवति, यस्य शब्दस्य रूपाणि एकस्मिन्नपि लिंगे न भवति
तदव्ययम् अव्ययविशेषणयोः अयमेव भेदः। ये संस्कृतरसिकाः सन्ति, संस्कृतभाषायां येषां प्रवेशः अस्ति, तेभ्यः जनेभ्यः इदमेकं वाक्यं महत्त्वपूर्णं वर्तते। अत एव अव्ययशब्दस्य लक्षणम् उक्तं। सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्नव्येति तदव्ययम्। एवं प्रकारेण उक्तम्। तर्हि अत्र पुनः अस्माभिः एतद् धर्तव्यं यत् ब्रह्मतत्त्वं वाण्याः अभिव्यक्तिं कर्तुं न शक्यते। वाण्या अभिव्यक्तुं न शक्यते। ईश्वरस्य निरूपणं वाण्या कर्तुं न शक्यते। तत्र सहायकिनी वर्तते वाणी, सहायता भवति, किन्तु यदि वाणी नास्ति एवं च ब्रह्मतत्त्वमहं न ज्ञास्यामि, इदं मिथ्या ज्ञानमस्ति। अहं वाणीप्रयोगं कर्तुं न शक्नोमि, अहं श्रोतुं न शक्नोमि चेत् मम किं भविष्यति? तर्हि अत्र अस्माभिः एतदेव ज्ञेयं, ब्रह्मतत्त्वम् एकं तादृशं तत्त्वमस्ति यत् तत्त्वं वाण्याः विषयः नास्ति। अस्तु, कालः सञ्जातः इति कृत्वा द्वाभ्यां श्लोकाभ्यां सत्रमिदम् अस्माभिः भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयात् अधर्मस्य पराभवः प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः।